यस् हरे नमः। क्लेशालङ्कारः नानार्थसंशयश्लेषः वर्ण्यावर्ण्य उभयाश्रयः। नानार्थसंशयः अर्थात् अनेकार्थविषयकः शब्दविन्यासः श्लेषः इति लक्षणम्। अने यः कोऽपि शब्दः यदि अनेकान् अर्थान् ब्रूते तर्हि तत्र श्लेषालङ्कारः इत्युच्यते। Where words intend to convey more than one meaning are used, the figure of speech is shlesha. Now it is of three kinds: prakrita shlesha, aprakrita shlesha, prakrita prakrita shlesha. Okay. नानार्थ संशयः अनेकार्थ गोचरः शब्दविन्यासः श्लेषः इति लक्षणम्। स च त्रिविधः. So this shloka shlesha is into three folds. वर्ण्याश्रमः वर्ण्याश्रयः अर्थात प्रकृत अनेकार्थ विषयक शब्द विन्यास रूपः प्रकृतश्लेषः। वर्ण्यः नाम उपमेयः। उपमेयम् उपमेयवाचक शब्दम् आश्रित्य यदि अनेकार्थस्य प्रकटनं क्रियते तर्हि प्रकृतश्लेषः इति उच्यते। अवर्ण्याश्रयः अर्थात अप्रकृतस्य उपमानस्य उपमानवाचकस्य शब्दस्य यदि अनेकार्थाः कथ्यन्ते तर्हि अप्रकृत अनेकार्थ विषय शब्दविन्यासरूपः भवति, तदानीम् अप्रकृतश्लेषः इति उच्यते। उभयाश्रयः यदि भवति वर्ण्यः वर्ण्योपयोगी यः शब्दः अवर्ण्यवाचकशः यः शब्दः उभयोः शब्दयोः यदि अनेकार्थाः कथ्यन्ते तर्हि प्रकृता प्रकृता अनेकार्थगोचरः भवति शब्दविन्यासः, तदानीं प्रकृता प्रकृतश्लेषः इति उच्यते। एतेषाम् इदानीं क्रमेण उदाहरणानि दीयन्ते। Where one meaning relates to the relevant and the other to the non-relevant one. That is prakrita aprakrita shleshah. इदानीं प्रकृता श्लेषस्य उदाहरणम् इदम्। सर्वदो माधवः पायात् सयोगङ्गाम् अधीधरते इति वर्तते। अस्य अर्थः कः? सर्वदो माधवः पायात् सयोगङ्गाम् अधीधरते इति वर्तते। अस्य सर्वं ददाति इति सर्वदः, सर्वं प्रयच्छति कः? माधवः। अतः सर्वदः माधवः पायात् अस्माकं रक्षणं करोतु। सः यः अगं गाम् अधीधरति। माधवः इत्यस्य अर्थः कः? माधवः इत्यस्य कृष्णः इत्यर्थः। माधवः इत्यस्य कृष्णः इति कथः अर्थः इति चेत् मायाः धवः माधवः। माया मीन्स् लक्ष्मीः। लक्ष्म्याः धवः भर्ता वर्तते। अतः लक्ष्मीपतिः विष्णुः यः अगं नाम पर्वतं गोवर्धनपर्वतं गां पृथिवीं च अधीधरते धृतवान् वामनरूपेण पृथिवीं धृतवान्, पुनः कृष्णरूपेण गोवर्धनपर्वतं धृतवान्। तादृशः माधवः लक्ष्मीपतिः श्रीकृष्णः विष्णुः सः पायात् रक्षेत् इति एकः प्रकृतः अर्थः। एतेषां शब्दानाम् उपयोगेन अप्रकृतः कश्चनः अर्थः अत्र भासते अस्माकं। कः अन्यः अर्थः? सर्वदा इति वक्तव्यं। सर्वदा
अर्थात् सर्वदा इति अव्ययं भवति। सर्वदा सदाकालम् इत्यर्थः। जाप्रत्ययान्तघटितम् अव्ययं। सर्वदा नाम सदाकालम्। उमादवः इति पदच्छेदः। सर्वदा उमादवः, उमायाः धवः उमादवः, माधवः न, इदानीम् उमादवः। उमायाः पार्वत्याः पतिः दवः, पतिः शिवः अस्मान् पायात्। सः सयो गंगाम् अदीदरत्। सः यः गंगां स्वशिरसि धृतवान्, गंगाम् अदीदरत्, सः शिवः अस्माकं पायात्, रक्षेत् इति द्वितीयः अर्थः। अयमपि अर्थः इदानीम् अप्रकृतार्थः इति नोच्यते। प्रकृतः एव अर्थः वर्तते, अतः प्रकृतश्लेषः। अयं कविः किं करोति? एकेनैव वाक्येन विष्णुं प्रार्थयति यथा, तद्वदेव शिवमपि प्रार्थयति। That poet wants to pray Shiva and Vishnu both. So he explained a sentence, he addressed a sentence, but through that sentence we will get two types of meanings. One is that may the husband of Lakshmi, Lord Vishnu, who is the giver of all things, Sarvadaha, who is the giver of all things, who gives all things to us. Vishnu is the giver. So the giver of all things, and who lifted the mountain. When Vishnu, in the incarnation of Krishna, Krishna lifted the mountain Govardhana Parvata and the earth in Vamana Rupi, in incarnation of Vamana. So he lifted the earth also. So no, he in Varaha Avatara, he lifted the earth, not in Vamana Avatara. In Varaha Avatara, he lifted the earth. So that Krishna, Vishnu, protect us, protect you. So this is the one meaning. And the second meaning is, may the husband of Parvati, Umayaha Patihi, Parvatyaha Patihi Shivaha, who carried Ganges on his head, protect you. So is the other meaning. So here the prayer, the poet is addressed both of Vishnu and Shiva, and the word Sarvado Madhavaha, the word Sarvado Madhavaha and Yogangam are used in such a way as to convey two meanings which are both relevant. So here one meaning is relevant and another one is non-relevant. ऐसा नहीं है, एवं नास्ति. Both the two meanings which are both relevant. So therefore this is an example of Prakritashlesha Alankaraha. So kavihi ubhayamapi प्रार्थयितुं प्रवृत्तः, स्तोतुं सः प्रवृत्तो वर्तते. अतः इदानीम् another example, अपरम् उदाहरणं वर्तते. त्रातः काकोदरो येन द्रोग्धापि करुणात्मना पूतनामरणख्यातः समे अस्तु शरणं प्रभुः. अत्र अर्थः कः? त्रातः काकोदरो येन, येन करुणात्मना रामेण, अदरः, दरः नाम भयम्, अदरः भयरहितः, द्रोग्धापि काकः रक्षितः. द्रोग्धा means द्रोहकर्ता. द्रोहकर्ता कः?
सः इन्द्रस्य पुत्रः जयन्तः काकरूपं स्वीकृत्य सीतायाः हानिं कृतवान्। अतः द्रोग्धा कः? काकरूपधरः जयन्तः। द्रोग्धापि सः काकः रामेण रक्षितः। सो अत्र काकोदरः इत्यस्य अत्र कथं पदच्छेदः क्रियते? काकः अधरः, काकोदरः इति अभूत्। अतः काकोदरः नाम रामचन्द्रेण अधरः भयरहितः द्रोग्धा काकोऽपि रक्षितः। अनन्तरं अनन्तरम् अन्यद्वाक्यं वर्तते। पूतनामारणख्यातः समेस्तु शरणं प्रभुः। पूतनामा, पूतं पवित्रम् इत्यर्थः। अतः पूतनामा इत्यस्य पवित्रनामधेयः कः? श्रीरामचन्द्रः। पूतनामा। अनन्तरं रणख्यातः, रणे युद्धे अत्यन्तं ख्यातिं गतः, प्रसिद्धिं गतः, प्रथितः इत्यर्थः। सः रामचन्द्रः मे शरणं प्रभुः रामचन्द्रः मे शरणम् अस्तु, मम रक्षकः अस्तु इति एकः प्रकृतः एव अर्थः। इदानीं रामचन्द्रस्य स्तुतिम् अकृतवान्, स्तुतिं कृतवान्। इदानीम् अनन्तरं पुनः कृष्णस्य स्तुतिं करोति। येन श्रीकृष्णेन काकोदरः, काकोदरः इति कालीयः, काकोदरः नाम कालीयः सर्पः। काकोदरशब्दस्य अर्थः कः? चक्षुश्रवं, काकोदरश्चक्षुश्रवम् अन्ति वर्तते। अतः सर्पः इत्यर्थः। अतः येन श्रीकृष्णेन काकोदरः, द्रोग्धापि काकोदरः, द्रोग्धा गोपालकानां द्रोहकर्ता वर्तते अयं काकोदरः, कालीयसर्पः। सोऽपि सर्पः रक्षितः, रक्षणं कृतवान् कः? श्रीकृष्णः। अनन्तरं पूतनामारणख्यातः इति वर्तते। पूतना मरणख्यातः इति पदच्छेदः अत्र भवति। अतः पूतनायाः, पूतनाख्य राक्षस्याः मारणकर्ता वर्तते। पूतनाम मारणख्यातः, मारणेन लोके ख्यातं गतः सः श्रीकृष्णः मे प्रभुः मे शरणम् अस्तु, मम रक्षकः भवतु इति उभयोरपि रामकृष्णयोः स्तोतव्यत्वेन प्रवृत्तः कविः। उभयोरपि अत्र स्तोतव्यत्वेन प्रकृतत्वात् प्रकृतश्क्लेशः इति उच्यते। समीचीनं किल? प्रातःकाकोदरो येन दृग्धापि करुणात्मना पूतनामारणख्यातः समेस्तु शरणं प्रभुः इति वर्तते। समीचीनम्। अर्थद्वयम् एकेनैव श्लोकेन अर्थद्वयम् उच्यते। इदानीं कश्चन रष्यादेशीयः पुरुषः अस्माकं समीपतः यदि अन्यत्र धावति, अन्यत्र गच्छति, तदानीं किं क्रियते अस्माभिः? पश्य, श्वेतः धावति, श्वेतः पुरुषः, श्वेतः, श्वेतः नाम शुक्लवर्णयुक्तः, अयं श्वेतः धावति। सः आगत्य मां प्रति श्वेतः इति उच्यते वा इति यदि निन्दां करोति, तदानीम् अन्यः वर्तते, त्वां प्रति मया न उक्तम्। अत्र कश्चन शुनकः आसीत्, सः शुनकः तत्र गतः, श्वा इतः गतः, श्वा इतः गच्छति इति मया उक्तं, श्वा इतः श्वेतः, अतः श्वा इतः गच्छति इति मया उक्तम्।
श्वेतः गच्छति इति नोक्तं मया इति वक्तुं शक्यते। एवम् अतः अत्र शब्दश्लेषः इति उच्यते। शब्दस्य शब्दं स्वीकृत्य अत्र श्लेषः अस्माभिः प्रतिपादितः। अनन्तरम् अप्रकृतश्लेषस्य इदम् उदाहरणं भवति इति पुनः श्वः ब्रूमः। हरे नमः।